अथ नवम प्रकरणम अष्टावक्र उवाच कृताकृते च द्वन्द्वानि कदा शांता निकर्षवा एवं ज्ञाते ह निर्भेदा भवत्याग परो व्रती कस्यापि तात धन्यस्य लोकचेष्टा बलवघनात् जीविते च बुभुक्षा च बुभुत्सो वशमं गतः अनित्यं सर्वमे वेदं तापत्रित यदूषितम् असारं निंदितं हेयमिति निश्चित्य साम्यति कोशौ बालो कोशौ कालो वयः किंवा यत्र द्वन्द्वानि नो नृणां तान्युपेक्ष्य यथा प्राप्तवर्ति सिद्धिमवाप्नुयात् नानामतं महर्षीणां साधूनां योगिनां तथा दृष्ट्वा निर्वेदमापन्नः को न साम्यति मानवः कृत्वा मूर्तिपरिज्ञानं चैतन्यस्य न किं गुरोः निर्वेदसमता अयुक्त्या यस्तारयति संसृतेः पश्य भूतविकारां स्वं भूतमात्रां यथार्थतः तत्क्षणात् बन्धनिर्मुक्तः स्वरूपस्थो भविष्यसि वासना इव संसार इति सर्वा विमुञ्चतः तत्यागो वासना त्यागात् स्थितिरद्य यथा तथा इति नवम प्रकरणम्।